इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना छात्राः स्वकीयसज्जतायां पूर्णविश्वासेन योजनाय प्रचोदिताः। शिक्षकाः प्रत्येकस्य छात्रस्य अध्ययनगतिं प्रति संवेदनशीलाः भवेयुरिति च। विभिन्नेषु विषयेषु विपक्षस्य विरोधात् लोकसभायाः कार्यम् एकदिवसाय स्थगितम्। RBI इत्यनेन रेपो रेट् इति सपाद 5% अपरिवर्तितमेव स्थापितमस्ति। रशिया अमेरिका देशौ च 4 वर्षेभ्यः अनन्तरम् उच्चस्तरीयसैन्यसंवादाय पुनः सहमतौ अभवताम्। अंडर-19 ODI क्रिकेट विश्वकप इति क्रीडायां भारत इंग्लैंड देशयोर्मध्ये संघर्षः जिम्बाब्वे देशे प्रचलति। भारतीयदलेन च 12,400 धावनाङ्कानां लक्ष्यं दत्तमस्ति। अपि च बैडमिण्टन एशिया टीम चैम्पियनशिप इति क्रीडायां भारतीयमहिलाः चीनदेशेन क्वार्टर फाइनल इति चक्रे पराजिताः। अद्य सायंकाले पुरुषदलं क्वार्टर फाइनल इति क्रीडायां दक्षिणकोरियादेशं सम्मुखीकरिष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना लोकप्रियस्य मनोरञ्जककार्यक्रमस्य परीक्षा पे चर्चा इत्यस्य 9मे संस्करणे छात्रैः सह संवादः कृतः। अद्य प्रकाशिते दृश्यचित्रे प्रधानमन्त्री छात्रान् परीक्षाकाले चिन्तायाः निवारणं कथं करणीयमिति विषये सम्बोधितवान्। संवादस्य परिसमाप्तिं कुर्वन् श्रीमोदी छात्रान् स्वकीयाः विशिष्टाः शिक्षणपद्धतयः विश्वसन्तु इति उपादिशत्। सः अवदत् यत् प्रत्येकस्य छात्रस्य विशिष्टा शैली भवति। स्वीय प्रस्तुतपद्धत्यां पूर्णविश्वासश्च महत्वपूर्णः अस्ति इति। पहली बात है, आप अपनी जो पैटर्न है उस पर पूरा भरोसा करो, लेकिन जो पैटर्न के लिए सुझाव देते हैं उसको ध्यान से सुनो, समझने की कोशिश करो, और उसमें आपको लगता है यार मेरी पैटर्न तो है लेकिन ये चीज मैं अगर जोड़ दूं तो अच्छा होगा, लेकिन किसी के कहने पर मत जोड़ो, अपने अनुभव से जोड़ो। प्रधानमन्त्रिणा उक्तं यत् शिक्षकाः प्रत्येकस्य छात्रस्य अध्ययनगतिं प्रति संवेदनशीलाः भवेयुरिति। सवावत् वेङ्कटेश नामकः एकः छात्रः श्रीमोदिनं पृष्टवान् यत् अंकानाम् अपेक्षया कौशलं महत्वपूर्णं भवति न वेति। मेरा नाम सबावत वेंकटेश है। आप बताइए कि स्किल ज्यादा जरूरी है या फिर मार्क्स ज्यादा जरूरी है? हर चीज में संतुलन होना चाहिए। एक तरफ झुकोगे तो गिरोगे कि नहीं गिरोगे? यस सर। और सही बैलेंस करके रहोगे तो गिरोगे क्या कभी? नो सर। तो शिक्षा और स्किल एक दूसरे के जुड़वा भाई बहन है, वो दो अलग नहीं है, लेकिन स्किल जीवन में बहुत अनिवार्य है। प्रधानमन्त्री निष्कर्षयन् अकथयत् यत् वास्तविकः आत्मविश्वासः स्वयमेव सत्येन युतं भवतीति। भारत अमेरिका व्यापारव्यवहारेण सह विभिन्नेषु विषयेषु विपक्षस्य विरोधात् लोकसभायाः कार्यम् एकदिवसाय स्थगितम्। अपराह्णे 12 वादने प्रथमस्थगनानन्तरं यदा सभा सम्मिलिता तदा कांग्रेसदलस्य, TMC दलस्य, DMK दलस्य च विपक्षिणः संसदसदस्याः पुनः सभामध्यमागत्य सर्वकारं विरुध्य विरोधघोषं घोषितवन्तः। पीठासीन अधिकारिणा सदस्याः सभायाः कार्यस्य अनुमत्यै निवेदिताः। विपक्षस्य मध्यकोलाहले मन्त्रिभिः स्वस्वमन्त्रालयाणां पत्राणि स्थापितानि। अध्यक्षेण पौनः पुन्येन आवाहिते सत्यपि विपक्षस्य सदस्याः स्वविरोधम् अन्ववर्तन्त। तदनन्तरं सभा दिनपर्यन्ताय च स्थगिता। केन्द्रीयो आयव्ययसत्रस्य चर्चायां निरन्तरविरोधत्वात् चर्चा अशक्यासीत्। तत्पूर्वं यदा लोकसभायाः दिनस्य अधिवेशनं जातं तदा लोकसभायाः अध्यक्षः ओम बिर्लावर्यः प्रश्नोत्तरकालं स्वीकर्तुं प्रायतत्। तथापि विपक्षस्य सदस्याः मध्यसभामागत्य कोलाहल कर्तुम् आरभन्त। सभाध्यक्षः विपक्षस्य सदस्यानां व्यवहारस्य विषये चिन्तां प्रकटितवान्। सभायाश्च कार्याय अनुमत्यै तान् आवाहयत्। सः अवदत् यत् संसदः आयव्ययसत्रस्य समये सभायां व्यवधानेन सभायाः 29 होरातोऽधिकः कालः व्यर्थः अभवदिति।
आप नियोजित तरीके से सदन नहीं चलाना चाहते, गतिरोध पैदा करना चाहते हैं। अभी तक 19 घंटे 13 मिनट सदन का समय बर्बाद हुआ है। 140 करोड़ जनता की अपेक्षा रहती है सदन चले, चर्चा हो, संवाद हो, लेकिन आप सभागृह की मर्यादाओं को समाप्त कर रहे हैं। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सौम्येव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। अनन्तरं लोकसभाध्यक्षः सदस्यान् सभायाः गौरवं मर्यादां च रक्षयितुम् उद्बुद्धवान्। श्रीबिर्लावर्यः अवदत् यत् देशस्य जनाः सभायाम् अर्थपूर्णचर्चायै सदस्यान् निर्वाचयन्ति, परन्तु विपक्षस्य सदस्याः कोलाहलं कृत्वा फलकानि दर्शयित्वा च सभां व्याकुलयन्तीति। भारतीय रिजर्व बैंक इत्यनेन रेपो दर प्रतिदान शुल्क प्रविधिः अपरिवर्तिता 5% एव स्थापितास्ति। वर्तमानस्य वित्तीय वर्षस्य षष्ठस्य अन्तिमस्य च द्विमासिक मौद्रिकनीतेः घोषणां कुर्वन् आरबीआई इत्यस्य प्रमुखः गवर्नर संजय मल्होत्रा इत्युक्तवान् यत् मौद्रिकनीतिसमित्या निर्णयोऽयं स्वीकृतः इति। अद्य राज्यसभायां प्रश्नकाले केन्द्रीय कृषिमन्त्री शिवराज सिंह चौहानः अवदत् यत् साम्प्रतं यावत् 47 लक्षाधिक 8 कोटि कृषकाणां किसान परिचय पत्राणि निर्गतानि सन्ति। सर्वकारः 26-2000 वर्षतः 27-2000 वर्षपर्यन्तं देशे 11 कोटि कृषकेभ्यः किसान परिचय पत्रदानस्य लक्ष्यं निर्धारितवान्। सः अवदत् यत् वर्तमानकाले 19 राज्येषु किसान परिचय पत्राणि निर्मीयन्ते। 90,02 कोटिः कृषकाश्च नेशनल क्रॉप इंश्योरेंस पोर्टल इत्यनेन सह संयोजिताः सन्तीति। अब हर एक किसान का भारत के एक अलग पहचान होगी। अब तक देश के 19 राज्यों में किसान रजिस्ट्री तैयार करने की प्रक्रिया प्रगति पर है और मुझे बताते हुए प्रसन्नता है, अब तक 8,47,00,000 से अधिक किसानों की आईडी बनाई जा चुकी है। अमेरिका रशिया देशौ चतुर्वर्षेभ्यः अधिककालानन्तरं प्रथमवारम् उच्चस्तरीय सैन्यसंवादं पुनः समारब्धुं सहमतौ अभवताम्। 21-2000 अन्ते उच्चस्तरीयः सैन्यसम्पर्कः स्थगितः आसीत्, यतः 22-2000 फरवरी मासे यूक्रेन देशे रशिया देशस्य व्यापक आक्रमणात् पूर्वं मास्को वाशिंग्टनयोः मध्ये संघर्षात्मिका स्थितिः अत्यधिकतया वर्धिता आसीत्। ततः डोनाल्ड ट्रम्पः द्वितीय कार्यकालाय प्रचारे अवदत् यत् सः शीघ्रमेव द्वन्द्वस्य समाप्तिं करिष्यतीति। शान्त्यर्थं तेन प्रस्तुताः बहवः प्रस्तावाः क्रेम्लिन् पक्षाय अपि अनुकूलाः आसन्। एषु यूक्रेन देशस्य केचन प्रदेशाः रशिया देशाय समर्पणीयाः स्युरिति प्रस्तावोऽपि अन्तर्भूतः आसीत्। पाकिस्तानदेशस्य राजधान्याम् इस्लामाबाद नगरस्य शिया धार्मिककेन्द्रे आत्मघातिनः आक्रमणेन 31 जनाः मृताः, 77 जनाश्च व्रणिताः सन्ति। आरक्षकाः आपदुद्धारदलं च स्थले आगत्य उद्धारकार्यम् आरब्धवन्तः। अन्ते क्रीडावार्तायां क्रिकेट प्रतिस्पर्धायां जिम्बाब्वे इति देशस्य हरारे क्षेत्रे भारत इंग्लैंड देशयोर्मध्ये आईसीसी अंडर-19 इत्यस्य विश्वचषक प्रतिस्पर्धायाः अन्तिमचक्रं प्रचलति। प्रथमतया क्रीडता भारतीयदलेन 11,400 धावनाङ्काः समर्जिताः। वैभव सूर्यवंशिना सर्वाधिकाः पादोन 200 धावनाङ्काः समर्जिताः। अस्यां प्रतिस्पर्धायां भारतीयदलं साम्प्रतं यावत् अपराजितं क्रीडति। एशियन बैडमिंटन चैंपियनशिप इति प्रतिस्पर्धायाम् अद्य चीनदेशेन किंगदाओ नगरे प्रागुपान्त्यचक्रे 0-3 अंकैः पराभूय भारतीय महिलादलं स्पर्धायाः नैरास्यपूर्णं समापनं समाकल्पयत्। अद्य सायंकाले पुरुषदलं च क्वार्टर फाइनल इति क्रीडायां दक्षिण कोरिया देशं सम्मुखी करिष्यति। इति वार्ताः।